अग्निमीळे पुरोहितं यज्ञस्य देवं होतारं रत्नधातमम्। ॐ दीपं ज्योति परं ब्रह्म दीपं ज्योति जनार्दनः दीपं ज्योति हरेत् पाप दीपं ज्योति नमस्तुते। ॐ मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरि। ॐ जलाग्रतदूरमदैति दैवं तदुषतस्य तथैवैति दूरङ्गमं ज्योतिषं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तं पावमानि द्विजानम् आयुः प्राणं प्रजां पशुं कीर्तिं समवर्चसं मह्यं दत्त्वा प्रदत ब्रह्मलोकम्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ सङ्गच्छध्वं संवदध्वं संवो मनंसि जानतां देवाभागं यथा पूर्वी सञ्जानानम् उपासते। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः दौ शान्तिः आप शान्तिः पृथिवी शान्तिः वनस्पतयः शान्तिः शान्तिरजदयः शान्तिः शान्तिरस्तु शान्तिः शान्तिः शान्तिः। ॐ।